ध्वस्तपातक संचय पाहि मां पापिनं घोरं संसारात् पदेवतान् बदजनयन्तु बधैरेणान् पितरो दोषयन्तु तथा नाजीवाति कतमश्च नैषां येन समाजदिष्पथा मित्रा वायन्त्यद्रुहः तेनानोविता भुवः यो न सोमस्य శ్రీపరాశర భట్టార్య శ్రీరంగే శపురోహిత శ్రీమత్సాంత సుదర్శిమాన్ శయసే మేతు భూయసే శ్రీపరాశర భట్టార్యాయ నమః గోవింద భట్టార్జి కాతన్యాన్ उदायत्त स्वरूपासा जीयान्मद्विश्रमस्थले विध्वस्ताशेषकल्मषः वस्तु त्वामुपयातोऽयं यामुनेयं नमामितम् प्रवतोऽनपान्नमोऽस्तु तुभ्यन्नमस्ते हेतयेतपुष्यैः विद्मते धाम परमङ्गुहा यत्समुद्रेऽन्तर्निहितासिनाभिः यान्तादेवा जनयन्ति विश्वं विशुङ्गाना चलति धनेषु सामृडाविधे गुणानामित्रश्च वरुणश्च प्रसिष्टौ यूयन्नः प्रवतोऽनपान्मरुतः सूर्यः